आजिक र कलश त्यो कुशमाथि कलशको मुखभित्र राखिदिनु है। आजिक र कलश नमः जलम जल चढाइदिनु गङ्गे च जगायतम जल यताबाट पूजा गर्नु है। अर्घ यो अर्घ उचालेर चुहाइदिउँ त मुखमा अलिकति अर्घ्यम समर्पयामि। यताबाट चढाउनु है, यताबाट यताबाट टुप्पोबाट चढाउनु क्या। यसो गर्नु न। ल भाइ भाइ अर्घ्यम समर्पयामि कलशदेवताभ्यो नमः। अक्षताहरूले पूजा गरिदिने अक्षण्ण नन्दनमा अक्षतम समर्पयामि। चन्दनम चन्दन चढाइदिने चन्दनम गन्धादारदरसिद्धि जौतिल मुखमा राखिदिनु। अगोसी तिलसी समर्पयामि गन्धपुष्पा चेत जलचन्दनं समर्पयामि कलशदेवताभ्यो नमः। पुष्प अक्षत चन्दनं नारायणाभ्यो नमो नमः। एउटा फल चढाइदिनु, फल टपरीमा राखिदिनु हुन्छ। पैसो मुखभित्र राखिदिनु। हिरण्य गर्भगर्भस्थं हिमं बीजं विवाहसु अनन्त पुण्य गन्धर्वाय नमः। खुल्लेर ध्यान गरौँ त। ओम देवदानव संवादे मध्यमान महातद उत्पन्नसि तदा कुम्भ विधयं ततय सर्वतीर्थानि सर्वतै स्थिताः त्वयि तीर्थानि भूतानि त्वयि प्राणप्रतिष्ठितां शिव स्वयस्तमेवासि विश्रुतं च प्रजापति आदित्य वसवा रुद्रा विश्वदेव सपैत्रिकां त्वयि तिष्ठन्ति सर्वे मे यथा कामफलप्रदां त्वं प्रसादीमं यज्ञे करुण जलद्रवं सान्निध्ये कुरु देवेश प्रसन्न भव सर्वदा। नमो नमस्ते स्फुटकाः प्रभादेशोऽस्य मङ्गलाय सुगन्धलनादिने नमो नमस्ते पाशपाणे नमस्तुभ्यं पद्मिनी जीवनायकं यावत् सुस्थिर भव सुप्रसन्न भव वरदो भव। कलशमा चढाइदिनु है। अब गणेश भगवान्लाई एउटा रातो फुल र दुबो लिएर गणेश भगवान्लाई हेरेर ध्यान गर्नु पर्यो है। ल हात जोडेर बस्नु। ल मैले चाहिँ यो बहिनीको जुन कर्म गर्दैछु शुभ होस्, राम्रो होस् भगवान्, यो शुभ साई पारेर मैले चाहिँ बहिनीको शुभ विवाहको निमित्त चाहिँ आज वाग्दान कर्म भन्छ, टिको टालो भन्छ अर्को अर्थमा होइन, यो कर्म गर्दैछु भनेर गणेश भगवान्सँग शरण पर्नु। ओम गणान्त्वा गणपति गुं हवामहे प्रणान्त्वा गणपति गुं हवामहे दिदिगान्त्वा निधिपति गुं हवामहे वसु हामजानि गर्भदं तमजासि गर्भदम् ओम हेरम्बे तमम्बिकाः तमसिद्धिबुद्धेः नागस्य नागरं तं गणाज चतुर्भुजम् भूषितैश्वर्यदिव्यै पाशङ्कुशपरशुदै आवयामि पूजार्थ रक्षार्थ च मम पथ न्यागते क्रीडार्थं पूजतासुरक्षेमः अम्बर्वस्व गणपतय सिद्धिबुद्धिसहिताय साङ्गाय सायुधान सवाना सपरिवारे रमासनं गम गणपतये नमः। गणेश भगवानमा चढाइदिनु है। ओम गम गणपतये नमः। आसनम एउटा कुशको टुक्रा चढाइदिनु गणेश भगवानमा। आसनम समर्पयामि गम गणपतये नमः। जल चढाइदिनु, जलं समर्पयामि गम गणपतये नमः। अत्र चन्दन अक्षतानि पूजामि चन्दनं गन्धाद्वारा यवसि तिलवसि समर्पयामि गम गणपतये नमो नमः। पुष्प जल अक्षत चन्दनं नारायण बेलम यहाँ गच्छन्ति वरदो भव। यहाँ जनै छोइदिनु, सुपारी छोइदिनु, गम गणपतये नमः। फल छोइदिनु, दक्षिणा भनेर यो चढाइदिनु। हिरण्य गर्भगर्भस्थं हिमं बीजं विवाहवसु अनन्त पुण्यं चन्द्रवाय नमः। फेरि फुल लिएर ध्यान गर्नु, शरण पर्नु गणेश भगवान्सँग। ओम रक्षे रक्षे गणाधीक्षे रक्षे त्रैलोक्ये रक्षक भक्तनाम भयं कर्ताः प्रणवार्दनं दैमातुरं कृता सिन्धु साहङ्गजपर्वं वरदस्तं परं देवी वाचिदार्थं वाचिदार्थदम् इदं फलं प्रियं ध्येयमर्पयामि गणाधिप। अनेन फलदानेन फलदास्तु सदा मम वक्रतुण्ड महाकाय कोटिसूर्ये समप्रभ आविघ्न कुरु मे देव सर्वकार्येषु सर्वदा। ओम गं गणपतये नमः। तिनै गणेश भगवानमा चढाइदिनु। ल एकछिन फुल लिएर ध्यान गरौँ। तपाईँहरूले नि फुल लिएर ध्यान गरेर बस्नु त एकछिन। ल फुल त छोडिहाल्छ है। हामी जुन यो कर्ममा बाँधिँदैछौँ, आबद्ध हुँदैछौँ, यो शुभ होस् भनेर भगवान्लाई गणेश भगवान्लाई सम्झेर ध्यान गरेर अलिक ठाडो गरेर बस्छ है। अलिक ठाडो होइन, अलि अलि अगाडि आऊ न। टाढा भयो। नानीले पनि अलि ठाडो मोडा गर है, म त छुचो छु नि फेरि। हरिः ॐ मानो भद्राः कर्तवो यन्तो विशतो तब्दासो अपरिता सद्विदः देवानो यथा सद्विवृद्धे असन्नपरायुवो रक्षितारो दिवे दिवे देवानां भद्रसुमतिर्ज देवानागुं रतिरनिवर्तताहं देवानागुं सङ्ख्यमुपसेदिनाहं भयं देवानागुं आयुपतिरन्तो जीवसे तान् पूर्वया निविदौ मे भयं भगमित्रमतिथि पचमश्रितं हरिमणं वरुणागुं समवस्तिना सरस्वतीनः सुभगामस्य करत् तन्नो वातो मयो भुवातु वैसजन्माता पृथिवी तत्पिता देवः तद्गर्वाणः समसुतो मयो भुवस्तदश्विना शृणतं दृढयुवं समिशाना जगतसुस्थस्पतिं धियन्नो वै वयं पुखानो यथा वेद साम सद्वृद्धिः रक्षिता परायोरः स्वस्ति नः इन्द्रो वृतसर्वाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नाच्यो अरिष्टनेमिः स्वस्ति नः बृहस्पतिर्दधातु बृहदस्वमरुतः विष्णुव्यातरः सुवम्यवानः विदजग्मयः अग्निजः मानवः सुरचेशो विश्वो देवावसगमन्यः भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाभिर्यजत्राः स्थिररङ्गैः तुष्टो वा सन्ततो नर्वैषेमहि देवहितैदाह्य इति स्वस्ति वाचनं श्रीमहागणाधिपतये नमो नमः। गणेश भगवानमा चढाइदिनु त हो, त्यहाँ चढाइदिनु ल। गम गणपतये नमः। ल कपालले पनि त्यही चढाइदिनु ल। भगवान्लाई नमस्कार गर्नु। गम गम गणपतये नमो नमः।